सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ पञ्चमोऽध्यायः। ऋषभ उवाच नायं देहोद्वेगभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये तपोदिव्यं पुत्रकायेन सत्वं शुद्धेध्यस्माद् ब्रह्मसौख्यं त्वनन्तं महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्घं महान्तस्ते समचित्ताः प्रशान्ताः विमन्यवः सुहृदः साधवो ये वामयीशे कृतसौहृदार्ता जनेषु देहं भरवार्तिकेषु गृहेषु जायात्मजरातिमत्सु न प्रीतियुक्ता यावदर्ताश्च लोके नूनं प्रमत्तः कुरुते विकर्म यथीन्द्रियप्रीतया प्रणोति न साधु मन्ये यतात्मनोऽयम् असन्नपि क्लेशदा स देहः पराभवस्तावदबोधजातो यावन्न जिज्ञासदात्मतत्त्वं यावत् क्रियास्तावधिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनः कर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावत् यथा न पश्यत्ययथा गुणेहां स्वार्थे प्रमत्तः सहसा विपश्चित् गतस्मृतिर्विन्दति तत्र तापान् आसाध्यमैथुन्यमघारमज्ञः पुंसस्त्रियामिथुनीभावमेतं तयोर्मितो हृदयग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैः जनस्य मोहोऽयमहं ममीति यदा मनोहृदयग्रन्थिरस्य कर्मानुबद्धो दृढाश्लतेत तथा जनसम्परिवर्तते स्माद् मुक्तः परं यात्यतिहाय हेतुं हंसे गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया ध्वन्त्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या मत्कर्मभिर्मत्कतया च नित्यं मद्देव सङ्गाद् गुणकीर्तनान्मे निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सद्र्यक् सश्रद्धया ब्रह्मचर्येण शश्वत् असम्प्रमादेन यमेन वाचां सर्वत्र मद्भावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृद्युध्यमसत्त्वयुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यम् कर्माशयं हृदयग्रन्थिबन्धम् अविद्यया साधितमप्रमत्तः अनेन योगेन यतोपदेशं सम्यग् व्यपोह्योपरमेत योगात् पुत्रांश्च शिष्यांश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युरनुशिष्याधतज्ञान् न योजयेत् कर्मसु कर्ममूढान् कं योजयन्मनुजोर्धं लभेत निपातयन्नष्टदृशं हि गर्ते लोकस्वयं श्रेयसि नष्टदृष्टिः योऽर्तान् समीहेत निकामकामः अन्योन्यवैरः सुकलेशहेतोः अनन्तदुःखं च न वेदमूढः
कस्तं स्वयं तदाभिज्ञो विपश्चिद् अविद्यायामन्तरे वर्तमानं दृष्ट्वा पुनस्तं सगृणः कुबुद्धिं प्रयोजयेद्वुत्पतघं येतान्तं गुरुर्न स स्यात् स्वजनो न स स्यात् पिता न स स्यात् जननी न सा स्यात् दैवं न तत् स्यान्न पतिश्च स स्यात् न मोचयेद्यः समुपेतमृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यदधर्म आराध अतो हि मां ऋषभं प्राहुरार्याः तस्माद् भवन्तो हृदयेन जाताः सर्वे महीयां सममुं सनाभम् अक्लिष्टबुद्ध्या भरतं भजध्वं शुश्रूषणं तद्भरणं प्रजानां भूतेषु वीरुद्भ्य उदुत्तमाये सरीसृपास्तेषु सबोधनिष्ठाः ततो मनुष्याः प्रमतास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये देवासुरेभ्यो मघवत्प्रधाना दक्षादयो ब्रह्मसुतास्तु तेषां बवः परसोत विरिञ्च वीर्यः समत्परोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुलये भूतमन्यत् पश्यामि विप्राः किमतः परं तु यस्मिन् ऋभिः प्रहुतं श्रद्धयाहम् अश्नापि कामं न तथाग्निहोत्रे धृता तनूरुषति मे पुराणी येनेह सत्वं परमं पवित्रं शमोद्धमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चित् येषां किमु स्यादितरेण तेषाम् अकिञ्चनानां मयि भक्तिभाजां सर्वाणि मद्दिश्यतया भवद्भिः चराणि भूतानि सुता ध्रुवाणि सम्भावितव्यानि पदे पदे वो विविक्तदृग्भिः तदुहार्हणं मे मनोवचोदृक्करणे हि तस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान्येन महाविमोहात् कृतान्तपाशान्न विमोक्तुं ईशेत्। श्रीशुक उवाच एवं मनुशास्यात्मजान् स्वयं मनुशिष्टानपि लोकानुशासनार्थं महानुभावः परमसुहृद्भगवान् ऋषभापदेश उपशमशीलानाम् उपरतकर्मणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्य धर्मम् उपशिक्षमानः स्वतनय शतज्येष्ठं परमभागवतं भगवज्जनपरायणं भरतं धरणिपालनायाभिषिच्य स्वयं भवन एव उर्वरित शरीरमात्रपरिग्रहः उन्मत्त इव गगनपरिधानः प्रकीर्णकेशः आत्मन्यारोपिताहवनीयो ब्रह्मावर्ताद् प्रवव्राज जडान्धमूकबधिर पिशाचो उन्मादघवध अवधूतवेषोऽपि भाष्यमानोऽपि जनानां गृहीतमौनव्रतस्तूष्णीं बभूव तत्र तत्र पुरग्रामाखर केटवाट कर्वट शिबिर व्रजघोषसार्थ गिरिवनश्रमादिष्व अनुपदम् अवनिचरापसदैः परिभूयमानो मक्षिकाभिरिव
वनगजः तर्जनताडनावमहेन श्रीवन घ्रावशकृद्रजः प्रक्षेप भूतिवात दुरुक्तैः तथा विगणयन्नेवासत्समस्तान् एतस्मिन् देहोपलक्षणे सधपदेश उपयानुभवस्वरूपेण स्वमहिमावस्थानेन समारोपिताहं ममाभिमानद्वाद अविकण्डितमनाः पृथिवीं एकचरः परिबभ्राम अतिसुकुमार करचरणोरस्तल विपुल बाह्वंस गलवदनाध्यावयव विन्यासः प्रकृतिसुन्दर स्वभावहास सुमुखो नवनलिनदलायमान शिशिरतारारुणायत नयनरुचिरः सदृशसुभग कपोलकर्णकण्ठनासोः विगूढस्मितवदन महोत्सवेन पुरवनितानां मनसि कुसुमशरासनम् उपदधानः परागवलम्बमान कुटिलचटिल कपिशकेश भूरिभारो अवधूत मलिन निज शरीरेण ग्रहगृहीत इवादृश्यत तर्हि वावस भगवान् लोकम् इमं योगस्याधा प्रतीपम् इवाचक्षानः तत्प्रतिक्रिया कर्म भीपत्सितम् इति व्रतमाजघरम् आस्थितः शयान एवाश्नाति पिबति खादत्यवमेहति हदति स्म चेष्टमान उच्चरित आदिग्धोद्देशः तस्य यः पुरीश सुरभि सौगन्ध्यवायुः तं देशं दशयोजनं समन्तात् सुरभिं चकार एवं गोमृगकाकचर्यया व्रजं स्तिष्ठम् आसीनः शयानः काकमृगगोचरितः पिबति खादत्यवमेहति स्म इति नानो योगचर्याचरणो भगवान् कैवल्यपतिर्ऋषभो विरत परममहानन्दानुभव आत्मनि सर्वेषां भूतानामात्मभूते भगवति वासुदेव आत्मनो अव्यवधानानन्तरोधर भावेन सिद्धसमस्तार्थ परिपूर्णो योगेश्वर्यानि वैहायस मनोजवान्तर्धान परकाय प्रवेशाधूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृप हृदयेनाभ्यनन्दते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते पञ्चमोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।